कनकधारास्तोत्रम् अङ्गम् हरेः पुलकभूषणमाश्रयन्ती भाङ्गनेव मुकुलाभरणम् तमालम् अङ्गीकृताखिल विभूतिरपाङ्गलीला माङ्गल्य दातु मम मङ्गल देवतायाः मुग्धा मुहोर्विदधति वदने मुरारे प्रेमत्र पप्रनिहितानि गता गतानि मालादृशोर्मधुकरीव महोत्पलेया सामे श्रियम् दिश तु सागरसम्भवायाः विश्वामरेन्द्रपद विभ्रमदानदक्षम् आनन्दहेतुरधिकम् मुरविद्विषोऽपि ईषन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दी वरोदर सहोदरमिन्दिरायाः आ मेलिता क्षमधिगम्यमुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकर स्थित भोज्यै भवेन्म भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजितश्वितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाः कालाम्बुदालिललितोदसि कैटभारेः धाराधरे स्फुरति या तटिदङ्गनेव मातुः समस्तजगताम् महनीय मूर्तिः भद्राणि मेदिशतु भार्गवनन्दनायाः प्राप्तम् पदम् प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन तदिह मन्थरमीक्षणार्धम् मन्दालसम् च मकरलयकन्यकायाः दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन शिशो विशन्ने दुष्कर्म घर्ममपनीय चिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाः यष्टा विशिष्टमदयोऽपि यया दयार्द्रदृष्ट्या त्रिविष्टपपदम् सुलभम् लभन्ते दृष्टिः प्रहृष्ट कमलोदर दीप्तिरिष्टाम् पुष्टिम् कृषिष्ट मम पुष्कर विष्टरायाः गेदेवतेति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थिति प्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभ कर्म फल रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै నమోస్ సోమామృత సోదరాయై నమోస్తు నారాయణ వల్ల భాయ సంపత్కరాని సకలేంద్రియ నందనాని సామ్రాజ్యదాన విభవాని సరోహాక్షి తద్వందనా దురితరణోద్యని మాతర నిశం कलयंतु मान्ये यत् कदाक्ष समुपासना विधिः सेवकस्य सकलार्थसंपदः संतनोति वचना गमनसंहि त्वं भजे सरसिज निलये सरोजहस्ते धवल तमां शुक गन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवन भूतिकरि प्रसीद मह्यम् दिग्धस्तिभिः कनक कुम्भमुखावसृष्ट स्वर्वाहिनी विमल चारु चल प्लुताङ्गीम् प्रातर्नमामि जगताम् जननीमशेषलोकाधिनाथ गृहिणीम् अमृताब्धिपुत्री कमले कमलाक्षवल्लभे त्वम् करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनाम् प्रथमम् पात्रमकृत्रिमम् स्तोवंति ये स्तोति भीरामो भीरन्वकम्‌ त्रये मायिं त्रिभुवनमातरम्‌ गुणाधिका गुरुतर भाग्य भाजिनो भवंति ते भूवि बुधभाविताशया भवंति ते भूवि बुधभाविताशया